नमो नमः। अहम प्रमोदः पाठकः। अस्मिन् सत्रे सर्वेषां हार्दं स्वागतम्। अस्मिन् सत्रे सर्वेषां हार्दं स्वागतम्। संस्कृत भारती पश्चिम महाराष्ट्र प्रान्तस्य गीता प्रवचन मालायां सप्तदश पुष्पाणि अद्य पर्यन्तं संलग्नानि सन्ति। अष्टादश पुष्पम् अद्य बद्धं भविष्यति। अद्य क- कलशोऽध्यायस्य शिखरोऽध्यायस्य रसास्वादम् अनुभवितुं सर्वे जनाः उत्सुकाः सन्ति। मोक्ष संन्यास योगस्य गूढार्थं गुह्यार्थं ज्ञातुं सर्वे समागताः सन्ति। तर्हि अखिल भारतीय प्रचार प्रमुखः मान्यवर्यः श्री शिरीषः भेडसगांवकरः महोदयः अस्मान् तस्य अमृतवाण्या अनुगृह्णात् इति अहं प्रार्थये। तस्मात् पूर्वं गीताध्यान श्लोकेन वयं कार्यस्य आरम्भं कुर्मः। गीताध्यान श्लोकं गायतुम् अहं अलकानंद महोदयाम् आह्वयामि। नमो नमः। अलकानंद महोदया कृपया गायतु। नमो नमः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवती मष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटन् ज्ञानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं
देवीं सरस्वतीं व्यासं ततो जयमुदीरये। धन्यवादः अलका महोदया। भवत्याः सुस्वरगायनेन भवती मङ्गलमयं मनोहरं सुखदं च वातावरणं निर्मितवती। अधुना गीता प्रवचनकारः, गीता निरूपणकारः, गीता मीमांसकः मान्यवर्यः श्री शिरीषः भेडसगांवकरः महोदयः अस्मान् मोक्षसंन्यास योगं बोधयेत् इति अहं प्रार्थये। कृपया बोधयेत्। सर्वेभ्यो नमस्कारः। अद्य 18 अध्याय विषये वयं किञ्चित् चिन्तनं कुर्मः। एषः अन्तिमः अध्यायः। अतः गीतामेकं मन्दिरमिति यदि वयं चिन्तयामः तर्हि एषः कलशाध्यायः। शिखरं भवति, शिखरस्य उपरि कलशः भवति। अतः कलशाध्यायः इति ज्ञानेश्वरमौली वर्णनं करोति। एतेन अर्थेन गीतायां भगवतः यः उपदेशस्य सारः अत्र अस्मिन् अध्याये दृश्यते। अतः एषः एकाध्यायी गीता इति अपि कथ्यते। तद्विषये वयम् अद्य चिन्तनं कुर्मः। सप्तदशे अध्याये अन्ते, सप्तदश अध्यायस्य अन्ते भगवता ब्रह्म नाम विषये उक्तम्। तत्र यदि कोऽपि अश्रद्धया ब्रह्मणः नामोच्चारणं करोति तर्हि तस्य सर्वं कर्म व्यर्थं गच्छति इति भावः तत्र अस्ति। अतः अत्र अर्जुनस्य मनसि कश्चन प्रश्नः उदेति। वस्तुतः अर्जुनः आरम्भे युद्धं त्यक्तुं, कर्मसन्न्यासं स्वीकर्तुम् उद्युक्तः आसीत्। परन्तु बहुविधप्रकारेण भगवान् तं बोधयति। विविधप्रकारेण तस्य प्रश्नानाम् उत्तराणि ददाति, समाधानं करोति। अतः कर्मसन्न्यासं न, परन्तु कर्मफलत्यागं कर्तुं तद्विषये अर्जुनः चिन्तयन् अस्ति। कर्मसन्न्यासस्य अपेक्षया कर्मफलत्यागः वरम् इति भगवता विविधप्रकारेण बोधितमस्ति। तथापि अर्जुनस्य मनसि काचित् शङ्का उदेति एव। अतः कर्मसन्न्यासः तथा च त्यागः, एतयोर्विषये किञ्चित् अधिकं विवरणं सः इच्छति। अतः सः आरम्भे एव तादृशं प्रश्नं करोति। अत्र अग्रे कर्मविषये
विविधप्रकारेण भगवता विवरणं कृतमस्ति। कर्ममीमांसा एव अत्र दृश्यते। वयं यदि 18 अध्यायस्य सामान्यतः स्थूलरूपेण यदि परिच्छेदान् कुर्मः तर्हि प्रथमश्लोकतः द्वितीयश्लोकतः 12पर्यन्तं कर्म मीमांसा दृश्यते। त्रयोदशतः 17पर्यन्तं सुस्पष्टं निर्णयं कर्म निर्णयं भगवान् कथयति। अग्रे कर्म कर्मांगानां ज्ञान कर्म कर्ता एतेषां विषये त्रिविधा वृत्तिः तत्र कथिता अस्ति। तस्य विवरणम् अग्रे तत्र वयं पश्यामः। सामान्यतः 40 श्लोकपर्यन्तं सात्विक राजस तथा तामस गुणैः वर्गीकरणं कथं भवति एतस्य विवरणम् अस्ति। अनन्तरम् 41 श्लोकतः यदि वयम् अग्रे पश्यामः तर्हि कर्म विषये अस्ति एव, परन्तु केन अर्थेन साधना कथं करणीया, साधना विषये तथा यः सिद्धिं प्राप्नोति तादृशः जनः कथं भवति तद्विषये विवरणं 56 श्लोकपर्यन्तम् अस्ति। अनन्तरम् अग्रे अर्जुनाय कृष्णः अन्तिमं बोधयति। 66पर्यन्तम् अग्रे ग्रन्थस्य समाप्तिः। एवं प्रकारेण वयं यद्यपि एषः दीर्घः अध्यायः अस्ति कश्चित्, तथापि वयम् एवं परिच्छेदान् कर्तुं शक्नुमः। तर्हि प्रथमं यदि अर्जुनस्य प्रश्नं यदि वयं पश्यामः तर्हि संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशी निषूद। संन्यासस्य तत्त्वं तथा च त्यागस्य तत्त्वं सः ज्ञातुम् इच्छति। भगवान् आरम्भे एव कथयति यत् संन्यासः इत्युक्ते काम्यानां कर्मणां न्यासः। पुनः त्यागः इत्युक्ते सर्वकर्मफलत्यागः। भिन्न भिन्न प्रकारेण विद्वांसः ऋषयः वदन्ति, अतः तद्विषये सम्भ्रमः न भवेत्। तदर्थं सः वदति अहं निश्चितं मम मतं कथयामि। अतः स्वमतं सः कथयति यत् यज्ञदानतपःकर्म न त्याज्यं कार्यमेव तत्। यज्ञ दानं तपः इति एतादृशं यत् कर्म विद्यते तद् न त्याज्यं, तत् करणीयमेव। कारणम् एतानि कर्माणि मनुष्यस्य मनः शुद्धं कुर्वन्ति, चित्तशुद्धिं कुर्वन्ति। अतः एतानि कर्माणि करणीयानि। परन्तु तानि अपि कर्माणि कथं करणीयानि? तर्हि सङ्गं त्यक्त्वा फलानि च। आसक्तिः मास्तु, अस्मिन् कर्मणि अपि आसक्तिः मास्तु। पुनः कर्मफलस्य चिन्तां न करोतु। एतत् कर्तव्यम् इति मत्वा एतत् कर्म करणीयम् इति भगवतः कथनम्। अग्रे एषः यः त्यागः सः कथं त्रिविधा भवति? तामसः त्यागः कः? राजसः कीदृशः? सात्विकः त्यागः कः?
एतत् सर्वं विवरणं कृत्वा अस्माकं पुरतः भगवान् स्थापयति। उत्तमः शिक्षकः तादृशः एव भवति यत् सः प्रश्नस्य सर्वं विवरणं वर्गीकरणं विश्लेषणं कृत्वा छात्रस्य पुरतः स्थापयति। तेन योग्यं किम् अयोग्यं किम् इति सहजतया छात्रः जानाति। भगवान् तथैव करोति। नियतस्य तु संन्यासः कर्मणो नुपपद्यते। यद् नियतकर्म अस्ति तस्य त्यागं कर्तुं कोऽपि न शक्नोति। परन्तु यदि बलात् मोहात् तस्य त्यागः क्रियते तर्हि सः तामसः त्यागः। पुनः कायक्लेशभयात् कष्टं भवति। यद्यपि करणीयं परन्तु कष्टं भवति अतः मास्तु इति मत्वा यदि त्यागः क्रियते तर्हि सः राजसः त्यागः यस्य उत्तमं फलं कर्ता न प्राप्नोति। परन्तु सात्विकः त्यागः कः? कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगम त्यक्त्वा फलं चैव स त्यागः सात्विको। करणीयम् इति मत्वा यत्कर्म नियतं यत्कर्म विहितं यत्कर्म क्रियते पुनः तदपि संगम त्यक्त्वा आसक्तिं त्यक्त्वा तस्य फलं त्यक्त्वा फलविषये चिन्ताम् अकृत्वा सः तत् कर्म करणम् एव सात्विकः त्यागः। एवं कर्म विषये विस्तरेण विवरणं भगवान् अत्र करोति इति दृश्यते। अतः एतादृशः यः सात्विकं त्यागं करोति अनेन शनैः शनैः यः ज्ञानं प्राप्नोति शुद्ध सत्वः भवति सत्वसमाविष्टः इति भगवता शब्दप्रयोगः अस्ति अग्रे। एतादृशः मेधावी छिन्न संशयः यः सः कथं चिन्तयति न द्वेष्टि कुशलं कर्म कुशले नानुशज्यते। यदि अकुशलं कर्म कश्चन करोति तर्हि तद्विषये सः द्वेषं न करोति तस्य तिरस्कारं न करोति अथवा कुशले नानुशज्यते। यः कुशलः तस्मिन् सः आसक्तः अपि न भवति। यतोहि कर्म सः करोति कर्म कर्म एव। अतः तद्विषये रागः वा द्वेषः वा न भवेत्। एतादृशी स्थिति अवस्था उत्तमः यः त्यागी तस्य कथं भवति इति भगवान् बोधयति। वस्तुतः एते ये बहवः विषयाः पूर्वम् उक्ताः एव सन्ति परन्तु अत्र तत्र कदाचित् सूत्ररूपेण पूर्वम् उक्तं परन्तु अत्र उपसंहाररूपेण पुनः भगवान् कथयन् अस्ति। अत्र भगवान् कथयति यत् कोऽपि कर्म विना स्थातुं न शक्नोति। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। पूर्वं तृतीय अध्याये कर्म विषये यद् विवरणं कृतं तत्रापि एषः भावः आगतः अस्ति एव। अतः यस्तु कर्मफलत्यागी स त्यागी अभिधि स त्यागी भवति। कर्म त्यक्तुं न शक्नोति कर्मफलत्यागं त्यागः करणीयः। अतः यस्तु कर्मफलत्यागी स त्यागी इत्यभिधीयते। पुनः अत्र कर्मणः फलं किं कथं भवति तर्हि अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं। ये अत्यागिनः तेषां तु एतत् फलं भवति एव तैः। परन्तु ये
त्यागिनः सन्ति तैः एतत् फलं भोक्तव्यं न भवति, न तु सन्न्यासिनां प्रजा। अतः यत्किमपि कर्म भवेत् तस्य कारणानि कानि? पञ्चकारणानि सन्ति। कर्म सत्कर्म भवतु वा असत्कर्म, न्यायं भवतु वा विपरीतं भवतु, तस्य पञ्च अङ्गानि सन्ति, पञ्चकारणानि सन्ति। अधिष्ठानं, कर्ता, करणं, पुनः विविधाः चेष्टाः। अधिष्ठानं वयं शरीरं भवति, तत् अधिष्ठानमेव कर्मणः। अतः करणम् इत्युक्ते साधनं, विविधाः क्रियाः, चेष्टाः इत्युक्ते क्रियाः। पुनः यद् अस्माकं हस्ते नास्ति, अधीनं नास्ति, यत् निसर्गतः भवति, भिन्न भिन्न बहिर्बाह्यकारणानि भवन्ति, तत्र सर्वं तद् दैवम् इति अत्र वयं योजयितुं शक्नुमः। अतः दैवं चैव अत्र पञ्चमम्। अतः यत्किमपि कर्म भवेत् तस्य एतानि पञ्चकारणानि भवन्ति। केवलं कर्ता यदि चिन्तयति अहमेव करोमि कर्म, तावदेव कर्मणः कारणं नास्ति। तर्हि पञ्चकारणानि सन्ति। एतेषु यदि मुख्यः तु कर्ता, परन्तु अन्यानि अपि कारणानि महत्त्वपूर्णानि सन्ति एव। तत्रापि यदि किमपि नास्ति तर्हि कर्म न भवितुम्। अतः एतानि पञ्च कारणानि। पुनः कर्म कथं भवति? तर्हि शरीरद्वारा मानसकर्म भवेत्, अथवा वाण्याकर्म भवेत्, शरीरवाङ् मनोभिर्यत् कथमपि यत् कर्म भवति तस्य सर्वस्य एतानि पञ्चकारणानि भवन्ति। अत्र यदि कर्ता अहं करोमि इति तस्य भावः यदि न भवति, अहङ्कारेण सः न चिन्तयति, तर्हि तत् कर्म न लिप्यते। अत्र यस्य नाहं कृतो भाव बुद्धिर्यस्य न लिप्यते, अहंकारः यदि न भवति, यदि कर्ता यः एतत् जानाति यत् एतानि पञ्चकारणानि सन्ति, अतः तेषां सर्वेषां युगपत् सम्भूय परिणामः कर्म। अतः अहंकारः यदि तस्य न भवति तर्हि हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। अर्जुनस्य यः प्रश्नः आसीत् यत् अहम् एतान् सर्वान् जनान् हन्मि तर्हि कियत् पापं भवेत्, तत्र भगवान् तं कथयति भवतः अहङ्कारः मास्तु। तद्विषये स्पष्टं सः। कर्मचोदना कथं भवति? त्रिविधा। ज्ञानं नेयं। ज्ञानं भवति तद् सा एव कर्म प्रेरणा भवति। नेयं यदस्ति तद् यदि अस्ति, यत्र परिज्ञाता अपि आवश्यकः। कर्म प्रेरणाः एताः तिस्रः सन्ति। करणं कर्म कर्तेति त्रिविध कर्म संग्रह। अग्रे ज्ञान विषये, कर्म विषये तथा कर्तुः विषये भगवान राजसम तथा सात्विकम, राजसम, तामसम त्रिविधम तस्य स्वरूपं वर्णयति। ज्ञानं सात्विकं ज्ञानं किं, राजसं ज्ञानं किं, तामसं ज्ञानं किं? तर्हि सर्वभूतेषु येनैकं भावम् अव्ययमीक्षते। यद् अत्र वैविध्यं दृश्यते, विविधता दृश्यते,
तत्र एकमेव तत्त्वं विद्यते इति हा जानाति। अविभक्तम विभक्तेषु, विभक्तानि यद्यपि सर्वाणि अत्र वस्तूनि दृश्यन्ते, परन्तु एतेषु सर्वेषु एकमेव परमतत्त्वं ब्रह्मतत्त्वं विद्यते इति यः जानाति तद् ज्ञानं सात्विकं ज्ञानं भवति। पुनः सर्वेषु भूतेषु विविधान् भावान्, नाना भावान् पृथक्तया यः पश्यति तद् ज्ञानं राजसं ज्ञानं। परन्तु एकस्मिन् कार्ये एव सर्वं यदि यः एतदेव सत्यम्, एतदेव योग्यम्, एतदेव कार्यम् इति यः चिन्तयति, अल्पम् अतत्त्वार्थं तद् तत्र अर्थपूर्णता नास्ति। तादृशं यद् भवति तत्र सः तामसं कर्म इति तादृशं भगवान् कर्म तामसं ज्ञानम्, अर्थात् ज्ञानस्य एतादृशं सात्विकं राजसं तामसम् इति स्पष्टीकरोति। तथैव कर्म विषये नियतं संगरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकम् उच्यते। संगरहितम्, आसक्तिरहितं, नियतं, पुनः अरागद्वेषतः कृतम्। रागः द्वेषः यत्र न भवति, पुनः फलापेक्षा न भवति, अफलप्रेप्सुना। पुनः पुनः एषः बिन्दुः भगवता कथितः अस्ति। तर्हि तादृशं कर्म सात्विकं कर्म। राजसं कर्म किम्? यत्तु कामेप्सुना कर्म साहंकारेण वा, अहंकारेण अहं करोमि इति भावः यत्र विद्यते, पुनः तत्र मनसि वासना भवति, कामना भवति। अनेन कर्मणा मया किमपि लब्धव्यम् इति भावः यत्र भवति, परिश्रमेण यत् क्रियते तद् राजसं कर्म। अनन्तरं यत्र अनुबन्धः न चिन्त्यते, पूर्वापर्य न चिन्त्यते, क्षयं हिंसाम् अनवेक्ष्य च पौरुषं स्वसामर्थ्यं कियत् अस्ति इति अपि चिन्तनं न भवति, पुनः मोहादारभ्यते, तादृशं यत् कर्म, यत्र एतादृशं वयं पश्यामः अस्माकं परितः अपि, इतिहासे अपि वयं पश्यामः यत् प्रतापराव गुर्जर नेस्सरी तत्र सः शिवाजी महाराजस्य सेनापति आसीत्। तर्हि बहलोल् खान् तस्य सैन्यं महता प्रमाणेन आसीत्, परन्तु एषः आवेशेण सप्तसैनिकैः सह आक्रमणं करोति। कथं सः जयं प्राप्नुयात्? एतत् स्वसामर्थ्यं न चिन्तितवान् सः। तर्हि एतादृशं यद् भवति तद् तामसकर्म इति भवति। अतः कर्मणः अपि एतादृशं सात्विकं किं, राजसं किं, तामसं किम्। अनन्तरं कर्तुः विषये मुक्तसंगो नहंवादी धृत्युत्साह समन्वितः सिद्धसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। सात्विकः कर्ता कः? तर्हि यः मुक्तसंगः, आसक्ति नास्ति, कस्मिन्नपि कर्मणि तस्य आसक्तिः न भवति। संघात् मुक्तः, अनहंवादी, अहंकारा न, अहं करोमि इति भावः नास्ति। पुनः धृति उत्साह समन्वितः, धृति धैर्यमस्ति तस्य, उत्साहः अपि अस्ति। कर्म तु एवं करोति यत् कश्चन आसक्तः जनः अपि तादृशम् उत्साहं दर्शयति, तादृशं तस्य उत्साहः दृश्यते। परन्तु सः मनसि मुक्तसंगः अस्ति। सिद्धसिद्ध्योर्निर्विकारः, सिद्धिः भवतु असिद्धिः भवतु,
मया कर्तव्यम् एतत्, मम कर्तव्यमस्ति, अतः अहं करोमि। सिद्धि असिद्धि मम हस्ते नास्ति। एवं विचिन्त्य यदि असिद्धि अपि भवति तर्हि पुनः उत्साहेन अग्रिमं कार्यं कर्तुं सः लग्नः भवति। एतादृशः यः कर्ता सः सात्विकः। रागी आसक्तः भवति, कर्मफलप्रेप्सु कर्मफलम् इच्छति, लुब्धो हिंसात्मकः, अशुचिः, शुचिविषये न चिन्तयति, हर्षशोकान्वितः। यदि कदाचित् कश्चन सफलः भवति हर्षान्वितः, यदि अपयशः भवति शोकान्वितः। एतादृशः राजसः अयुक्त प्राकृतस्तब्ध शठो नैष्कृतिको लसः। शठा यः कुटिलः, पुनः नैष्कृतिकः अलसः। नैष्कृतिकः शठः यः यस्य मनसि दुर्भावना अस्ति तादृशः। अलसः आलस्यं यस्य, विषादी दीर्घसूत्री च, दीर्घकालपर्यन्तं कार्यं कुर्यात् तदेव। पुनः सर्वदा सः आक्षेपं कुर्वन् भवति, अन्येषां विषये दूषणं ददाति। अनेन मम कार्यं न भवति, तेन मम न भवति, एषः एवं करोति, सः एतादृशः। एतादृशान् जनान् वयं पश्यामः अस्मान् परितः। अतः कार्यकर्ता कथा भवेत्, कर्ता कथम्। एते त्रयः श्लोकाः चिन्तनीयाः अस्माकं सर्वेषां। ये वयं कार्यकर्तारः, अस्माकं सर्वेषां कृते चिन्तनार्थम् अत्यन्तं महत्त्वपूर्णः एते श्लोकाः सन्ति। अतः कर्ता सात्विकः, राजसः, तामसः कीदृशः भवति, तद्विषये भगवता अत्र विवरणं कृतमस्ति। एवं बुद्धेः धृतेः अपि विवरणं भगवान् करोति। प्रवृत्तिं च निवृत्तिं च कार्ये भयाभये बंधम मोक्षम च या वेत्ति बुद्धि सा पार्थ सा। सा बुद्धि या प्रवृत्ति का अस्ति, निवृत्ति कीदृशी, पुनः कार्य अकार्ये अपि भय अभय बंधम केन भवति, मोक्षः केन भवति। मनसि वासना भवति तर्हि बन्धः भवति। अतः आसक्तिं विना यदा करोति तदा मोक्षः भवति, बन्धः न भवति। एतद् यः सम्यक् जानाति सा बुद्धि सात्विकी भवति। धर्मम अधर्मम कार्यम अकार्यम यथावत् जाना, यथा नास्ति तथा जाना, तथा अवगच्छ, सा बुद्धि राजसी। पुनः विपरीतम धर्मम एव अधर्मम एव धर्मम इति मन्यते, सा तमसा वृता बुद्धि, सर्वार्थान् विपरीता। एतादृशी या बुद्धि सा तामसी बुद्धि। तथैव धृतिविषये धृत्या यया धारयते मनः प्राणेन्द्रियः क्रियाः योगेन अव्यभिचारिण्य धृति सा पार्थ सा। मनः प्राणाः इन्द्रियाणि, इन्द्रियाणां क्रियाः, एतत् सर्वं योगेन अव्यभिचारिण्या धृत्या। धृति कीदृशी, या योगयुक्ता भवति, इत्युक्ते भगवता सह या युक्ता भवति। पुनः व्यभिचारः नास्ति, अव्यभिचारिणी तादृशी या धृति सा सात्विकी। इत्युक्ते यत् धर्म्यं तदेव करोति, अनुचितं न करोति, तादृशी धृति।
धर्म यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिस्सा पार्थराजस्य। या फलाकांक्षी भवति, फलम आकांक्ष फलस्य आकांक्षा तादृशी या धृति सा राजसी धृति भवति। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति। सर्वदा स्वप्ने भवति, भयव्याकुलः भवति, शोकेन ग्रस्तः भवति, तादृशी सर्वदा या धारणा भवति सा तामसी धृति। तथैव सुखस्य विषये, सुखम अग्रे आरंभे विषमी कष्टम, परंतु परिणामे अमृतोपम। परिणामः उत्तम, आरंभे कष्टम, परिश्रमः करणीयः भवति। अध्ययने आरंभे कष्टं भवति एव, परिणामः उत्तमः भवति, तर्हि सुखं भवति। तत् सुखं सात्विकम्, तत् आत्मबुद्धिप्रसादकम्, येन आत्मनः विषये यस्य बुद्धिः सम्यक् जानाति, तादृशी बुद्धिः यत्र भवति, पुनः सा प्रसादय, तेन प्रसन्नता लभ्यते, तत् सुखं सात्विकं सुखम्। परंतु विषयेन्द्रिय संयोगात् इंद्रियाणाम् अनुधावति, तेन विषयाणां तु वर्धनं भवति एव, तद् अग्रे आरंभे सुखकरं भवति, परन्तु तस्य परिणामः विपरीतः दुःखं जनयति। तादृशं राजसं, तद् राजसं सुखम्, यत्र अग्रे अनुबन्धे च, यदग्रे चानुबन्धे च सुखं मोहनमात्मकं, सुखं मोहनं भवति, मोहकरं भवति, मोहेन ग्रस्तं भवति। पुनः निद्रालस्य प्रमादो, यत्र निद्रा आलस्यं प्रमादः, तेन कारणेनैव, अलस्य कारणेन निद्रायाः कारणेन प्रमादाः भवन्ति, हानिः भवति एव, तत् सुखं तामसं सुखम्। एवं केचन एतादृशा कानिचित् एतादृशानि उदाहरणानि तेषां विवरणं कृत्वा अग्रे भगवान् कथयति यत् विश्वे यत्किमपि अस्ति तत्सर्वं त्रिभिः गुणैः व्याप्तमस्ति। यदग्रे चानुबन्धे च सुखं क्षम्यतां न तदस्ति पृथिव्यां दिवि देवेषु वाप्, यत्किमपि देवेषु अपि यत्किमपि भवति सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः न तदस्ति न भवति। प्रकृतिजै त्रिभिः गुणैः मुक्तं न भवति। सर्वं त्रिभिः गुणैः एव व्याप्तमस्ति। अतः या श्रुतिः प्रकृतिः अस्ति सा प्रकृति त्रिभिः गुणैः एव बद्धा अस्ति। वयं 14 अध्याये तद्विषये विस्तरेण दृष्टवन्तः। तर्हि एतैः त्रिभिः गुणैः सर्वं पृथिव्यां व्याप्तमस्ति। तत्तु पूर्वतन उदाहरणैः अपि स्पष्टं, परन्तु साक्षात् मनुष्यजीवने तस्य कथं परिणामः भवति। तर्हि मनुष्यः अपि एतैः त्रिभिः गुणैः एव व्याप्तः अस्ति। अनेन कारणेन मनुष्याणाम् अपि एवं वर्गीकरणं दृश्यते।
कथं दृश्यते? इतः अग्रे अग्रिम ये श्लोकाः सन्ति, अत्र आरम्भे चातुर्वर्णे व्यवस्थायाः वर्णनम्। अस्मिन् विषये बहूनां शङ्काः भवन्ति, सम्भ्रमः भवन्ति। अस्मिन् साम्प्रतं तु तद्विषये चर्चा अपि बहुविधप्रकारेण भवति। अतः एषा महत्त्वपूर्णः। ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। स्वभावप्रभवैः गुणैः, एतत् पदं महत्त्वपूर्णम्। स्वभावप्रभवैः, स्वभाव स्वेन सह जायते, भवति भवति, तादृशाः ये गुणाः। इत्युक्ते मनुष्यस्य जन्म समये एव सः यानि यत् स्वभावं स्वीकृत्य आगच्छति। कथं भवति? पूर्वजन्म कारणेन तस्य कश्चन स्वभावः भवति, पूर्व संचित कर्म आगच्छति एव, तेन एव विविधता दृश्यते। अन्यथा विविधतायाः तर्कसङ्गतम् उत्तरं वयं वक्तुं न शक्नुमः। अतः एषः यः स्वभावः भवति सः भिन्न भिन्न प्रकारेण, तस्य या भिन्नता, तेन कारणेन मनुष्येषु अपि भिन्न भिन्न स्वभावजनाः दृश्यन्ते। तेन तेषां कर्माणि अपि विविधानि दृश्यन्ते। कीदृशानि? शमोदमस्तपश्शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावः। येषां स्वभावजं कर्म ब्रह्मकर्म भवति। ते कीदृशाः भवन्ति? शमोदमस्तपश्शौचं, तेषां स्वभावः एव तादृशः। यत् ते शमनं दमनं स्वमनसा, मनसि ये दुर्गुणाः सन्ति तेषां दमनं शमनं ते कुर्वन्ति, तपः कुर्वन्ति। शौचं, शुचिता विषये ते सावधानाः भवन्ति। क्षान्तिरार्जवमेव च, ते क्षमां कुर्वन्ति। स्वभावस्य या रुजुता भवति, आर्जवं सरलता, तर्हि तत्र नास्तिकं न भवति। भगवान् ईश्वरः नास्ति एव, एतादृशः भावः न भवति, आस्तिक्यं भवति। तर्हि ज्ञानं विज्ञानं प्राप्तुं ये प्रयत्नं कुर्वन्ति तादृशः केषाञ्चन स्वभावः, कर्म स्वाभाविकं तादृशं भवति। ते ब्राह्मणाः, ब्रह्म जानन्ति ते ब्राह्मणाः। शौर्यं तेजो धृतिर्दार्क्ष्यं युद्धे चाप्यपलायनं दानम् ईश्वर भावश्च क्षात्रं कर्म स्वभावश्च। येषां सहजतया तेषां व्यवहारे शौर्यं दृश्यते, कर्मणि तेजः, तेजस्विता दृश्यते, धैर्यं दृश्यते, दक्षता दृश्यते। पुनः यदि प्रसङ्गः भवति युद्धस्य, तर्हि ते पलायनं न कुर्वन्ति, भीरुतां न भवति। दानम् ईश्वरभावश्च, दानभावः, पुनः ईश्वरत्वम्, अहं प्रभुताभावः, तादृशः ये सन्ति स्वाभाविकं ते क्षत्रियाः। क्षमां त्रायन्ते ते क्षत्रियाः। कृषिगौरक्षवाणिज्यं वैश्यकर्म स्वभावज। केषाञ्चन कृषिविषये एव रुचिः भवति, बाल्यकालात् एव तादृशं दृश्यते। अतः कृषि वा गौरक्षा वा वाणिज्यं वा एतादृशं धनविषये ये विविधप्रकारेण कार्यं कुर्वन्ति, विशति
सर्वत्र धनं प्रसरति। तर्हि तादृशं येषां कर्म ते वैश्याः। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावः। ये अन्येषां साहाय्यं कर्तुम् इच्छन्ति भिन्न भिन्न प्रकारे, तेषां कौशलं भवति, कौशलकारणेन तादृशः स्वभावः एव अन्येषां सहकार्यस्य स्वभावः। जनानां कृते काष्ठकार्याणि आवश्यकानि, तर्हि तक्षकः तदर्थं जनानां कृते तक्षककार्याणि करोति, अथवा चर्मकारः भवतु, भिन्न भिन्न ये किं येषां कार्यकौशलं विद्यते कर्मकराः तादृशाः, एतादृशं ये कर्म कुर्वन्ति, सेवां कुर्वन्ति समाजस्य, ते शूद्राः। शूद्राः शूद्राः न शूद्राः शूद्राः यदि वयं कोशे पश्यामः तर्हि अन्येषां शुचा येषां हृदयं द्रवति, शुचा द्रवति, शुच शोक इति शब्दं वयं जानीमः, दुःखं शोकं, तर्हि शुचा शोकेन द्रवति, हृदयं द्रवति, ते शूद्राः। अतः अन्येषां दुःखं दृष्ट्वा ये सहजं तेषां साहाय्यार्थं ते शूद्राः। अतः तेषां स्वाभाविकं कर्म सहजं तादृशं कर्म। कश्चन पतति तस्य, तर्हि केचन अनुक्षणं धावन्ति तं तस्य सेवां कुर्वन्ति, केचन दूरतः पश्यन्ति, केचन मार्गदर्शनं कुर्वन्ति, परन्तु केषाञ्चन एतादृशः स्वभावः भवति यत् ते अनुक्षणं सेवां कर्तुं धावन्ति, तादृशाः ते शूद्राः। अतः एतेषाम् एवं प्रकारेण चतुर्विधप्रकारेण जनानां कर्माणि दृश्यन्ते। तानि कर्माणि भगवान् कथयति, स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। स्वकर्म निरतः सिद्धि यथा विन्दति तच्च। एवं स्वभावानुसारं स्वकर्मणि ये रताः भवन्ति, ये तत्रैव एकाग्रतया लग्नाः भवन्ति, ते संसिद्धिं प्राप्नुवन्ति, ते अन्तिम गन्तव्यं तावत् गन्तुं शक्नुवन्ति, सिद्धिं प्राप्नुवन्ति। एतादृशाः स्वकर्म निरताः ये सन्ति ते कथं सिद्धिं प्राप्नुवन्ति, भगवान् कथयति। अतः अहम् उक्तवान्, एषः परिच्छेदः साधना परिच्छेदः इति वयं वक्तुं शक्नुमः। अग्रे केचन श्लोकाः, यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। यतः भूतानां प्रवृत्तिः भवति, कुतः तर्हि तद् यद् परमतत्त्वं येन सर्वमिदं ततं, येन सर्वं व्याप्तमस्ति, तत् परमतत्त्वं, तत् तत्त्वं ये स्वकर्मणा यजन्ति, स्वकर्मणा पूजयन्ति, ते सिद्धिं विन्दन्ति। स्वकर्मणा, कर्मद्वारा इत्युक्ते यद् यत् कर्म अहं करोमि मम स्वभावानुरूपं शम्भो तवाराधनम् इति वयं वदामः। तर्हि तादृशं कर्म स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। भगवान् कथयति, एवं स्वकर्मणा अभ्यर्च्य, स्वकर्मणा एतादृशं ये भगवन्तं पूजयन्ति ते मोक्षं प्राप्नुवन्ति। यद्यपि केचन चिन्तयन्ति यत्
मम यत् कर्म तत्र कश्चन दोषं पश्य किमपि कमपि दोषं पश्य यदि एतादृशं दोषं पश्यन्ति चेत् सर्वे जनाः स्वस्वकर्मणि दोषं पश्यन्ति एव अन्यस्य कर्म अधिकं सम्यक् भासते मम अपेक्षया सः सुखी मम प्रतिवेशी सुखी इति भावः सर्वेषां मनसि आगच्छति परन्तु भगवान् कथयति श्रेयान् स्वधर्मो विगुण परधर्मात् स्वनुष्ठिता परधर्मस्य पर अन्यस्य यः स्वभावजं कर्म तेन कस्यापि सुखं न भवति स्वधर्मो एव श्रेया अतः स्वकर्मणि स्वकर्म निरतः एव भवेत् जनः अतः स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् एतादृशं स्वभावनियतं कर्म यः करोति स्वभावानुसारं यः कर्म करोति सः एव पापात् मुक्तः अर्जुनस्य प्रश्नः पापविषये एव आसीत् अतः अहं युद्धं करोमि चेत् पापं प्राप्स्यामि इति अर्जुनस्य प्रश्नः अतः भगवान् कथयति भवान् संन्यासं स्वीकरोति पापं प्राप्नुयात् युद्धकर्म इति भवतः स्वभावः तादृशः सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवा सर्वाणि कर्माणि तत्र कश्चन दोषः दृश्यते एव यथा अग्निं परितः धूमः भवति तथैव इति उपमा भगवता दत्ता अस्ति अतः सदोषम् अपि कर्म न त्यजेत् परन्तु तत् कर्म कथं करणीयम् असक्तबुद्धि सर्वत्र असक्तबुद्धि कर्मणि अपि स्वकर्मणि अपि आसक्तिः मास्तु जितात्मा विगतस्पृहा येन मनः जितं मनः यस्य बुद्धेः अनुरूपं धावति मनसः पृष्ठतः एषा न धावति विगतस्पृहा यः निरीच्छः यत् कर्म अहं करोमि तेन एव समाहितः मनसि कापि स्पृहा नास्ति नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सा परमां नैष्कर्म्य सिद्धिं प्राप्त नैष्कर्म्य सिद्धिं मोक्षः यत् कर्म जायमानमस्ति विश्वे सर्वत्र वयं नवमे अध्याये दृष्टवन्तः यत् एतादृशं यत् कर्म जायमानमस्ति तस्मिन् कर्मणि एतत् शरीरमपि इति विचिन्त्य गुणः गुणेषु वर्तन्ते इति मत्वा न सज्जते तादृशा भावः यस्य नैष्कर्म्य सिद्धिं परमां सा प्राप्त सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या यः एतादृशः यः सिद्धिं प्राप्नोति स ब्रह्म कथं प्राप्नोति शृणोतु सा ज्ञानस्य पराकाष्ठा ज्ञानस्य परानिष्ठा बुद्ध्या विशुद्धया युक्त सा बुद्ध्या विशुद्धया बुद्ध्या यस्य बुद्धि विशुद्धा अस्ति सात्विकी अस्ति सत्व समाविष्टा अस्ति शुद्ध सत्वं येन स्वबुद्धौ प्राप्तमस्ति इत्युक्ते बुद्धि शुद्ध सत्वगुणी वर्तते धुत्यात् मानं नियम्य च आत्मानं यः नियतं करोति नियम्य व्यवहरति शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ युध्यति रागः अपि द्वेषः द्वौ अपि त्यजति तत्र किमपि कर्म सः न क्रोधेन न द्वेषेण करोति न आसक्ति न प्रेम्णा करोति रागेण करोति एवं शब्दादीन् विषयान्
विषयैः सः ग्रस्तः न भवति। विषयाः तु भवन्ति एव, ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि स्वस्वकर्मणि भवन्ति एव, परन्तु तत्र सः आसक्तः न भवति। तस्य मनसि प्रतिक्रिया, रागस्य प्रतिक्रिया वा द्वेषस्य प्रतिक्रिया न भवति। तदर्थं विविक्तसेवी। रामकृष्ण परमहंसः बहुवारं तेषां प्रवचने वचने उपदेशे कथयन्ति यत् मध्ये मध्ये गृहस्थेन अपि मध्ये मध्ये एकान्तवासः सेवनीयः। विविक्तसेवी एकान्तवास, एकान्तः भवेत्, तेन आत्मचिन्तनं। एक विविक्तसेवी लघ्वाशी, लघ्वाशी या मिताहारी, यतवा कायमानस, यस्य वाक् वाणी काय शरीरं मनः सर्वं नियतं भवति। ध्यानयोग परो नित्यं वैराग्यं समुपाश्रितः। यः भगवतः ध्याने एव रतः भवति, भगवत् चिन्तने एव सर्वदा सः रतः भवति, वैराग्यं समुपाश्रितः, येन भौतिक जीवने ये त्रिगुणात्मिका या सृष्टि अस्ति तस्मिन् विषये इन्द्रियाणां ये विषयाः सन्ति तेषु येन वैराग्यं प्राप्तमस्ति, वैराग्यं समुपाश्रितः। पुनः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य त्यजति। किम्? अहंकारं त्यजति, बलं त्यजति, दर्पं त्यजति, कामं क्रोधं परिग्रहं, परिग्रहं मम मम मम, तेन मम इति मत्वा सर्वाणि वस्तूनि वयं सङ्गृह्णीमः। परिग्रह विमुच्य निर्ममो शान्त, यः निर्ममः भवति, ममत्व इति भावः न भवति, शान्तः भवति, मनः अपि शान्तं। यदि वस्तूनि वयं सङ्गृह्णीमः तस्य रक्षणे एवं भिन्न भिन्न कारणैः वयम् अस्वस्थाः भवामः, उपभोगेन अपि अस्वस्थाः भवामः। अतः यथा निर्ममत्वं भवति तदा एव मनः शान्तं भवति। यः शान्तः भवति सः ब्रह्म प्राप्तुं योग्यः भवति, ब्रह्मभूयाय कल्पते। एतादृशः यः ब्रह्मीभूतः भवति, ब्राह्मी भवति, द्वितीय अध्याये वयम् अन्तिमे श्लोके दृष्टवन्तः। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति। एषः ब्रह्मभूतः, मनसि रागः नास्ति, द्वेषः नास्ति। अतः रागद्वेषवियुक्तैस्तु विषयान् इन्द्रियैश्चरन् सः प्रसन्नः, प्रसादम् अधिगच्छति। अतः प्रसन्नात्मा न शोचति न काङ्क्षति। समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। सः सर्वेषु भूतेषु समत्वं पश्यति, सर्वत्र एकमेव परमा, एकः एव परमात्मा, आत्मवत् सर्वभूतेषु इति तस्य भावः। समः सर्वेषु भूतेषु मद्भक्तिं परां भक्तिं प्राप्नोति। भक्त्या माम् अभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। तर्हि एवं सम्यक् यः मां जानाति सः भक्त्या मां प्रविशति, मद्रूपः भवति, भक्तः भवति। इत्युक्ते मम मत्तः विभक्तः न भवति, मत्तः भिन्नः न भवति, मद्रूपः भवति, भक्तः भवति। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात् अवाप्नोति शाश्वतं पदम्। सर्वकर्माणि कुर्वाणः, सः यानि तस्य नियतकर्माणि, विहितकर्माणि तानि करोति, कर्माणि न त्यजति। कुर्वाणः मम आश्रयं स्वीकृत्य मयि मनः संस्थाप्य मम कृपया प्रसन्नतां प्राप्नोति। तदेव
तस्य मनः यदा प्रसन्नं भवति तदेव सुखम्। तच्चिरं सुखं सः प्राप्नोति, शाश्वतं प्राप्नोति, अव्ययं, तन्न नश्यति। एतादृशी सर्वदा प्रसन्नता, पूर्णता सः प्राप्नोति, तदेव अन्तिमम् अस्ति। सः एव मोक्षः, तदेव सुखं। सुखम् अत्यन्तिकं यत् तत् बुद्धिग्राह्यमतीन्द्रियम् इत्यादि वयं दृष्टवन्तः पूर्वं। तर्हि एवं साधनां कुर्वन्, कीदृशीं साधनां कुर्वन्, कथं प्रयत्नरतः मनुष्यः एतादृशं शाश्वतं पदं प्राप्नोति, एतस्य विवरणं भगवता अत्र कृतमस्ति। वस्तुतः अत्र सर्वं सः तस्य कथनं समाप्तमेव। अतः अन्तिमे चरणे सः अर्जुनं विशेषत्वेन बोधयति, चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं। सर्वाणि कर्माणि मयि सन्न्यस्य मच्चित्तः सततं भव, मम चिन्तनं करो, अनन्यचेता सततं मच्चित्तः सततं भव। एवं भव, मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। यदि सर्वदा मम चिन्तनं करोषि तर्हि भवान् मत्प्रसादात् तरिष्यसि। सर्वदुर्गाणि, सर्वाणि संकटानि भवान् तरिष्यसि, मुक्ता, संकटेभ्यः मुक्ता भविष्यति। संकटानां भवान् परिहरणं कर्तुं शक्नोति। अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनश्यसि। तर्हि मयि चित्त मच्चित्तः भवति इति यदि भवान् न अङ्गीकरोति, अहमेव कर्ता इति यदि भवता मनसि भावः दृढा, सा एव यदि दृढा भवति, विनश्यसि, भवता विनाशः। अतः यदहङ्कारमाश्रित्य न योत्से इति मन्यसे। परन्तु एतदपि चिन्तयतु, यद् अहङ्कारेण भवान् यदि न योत्से इति चिन्तयसि, तदपि न शक्यते। कारणं भवतः प्रकृतिः तादृशी नास्ति, भवतः स्वभावः तादृशः नास्ति। मिथ्यैष व्यवसायः प्रकृतिस्त्वां नियोक्ष्यति। भवतः स्वभावः, भवतः गुणाः एव तादृशाः सन्ति यद् भवान् युद्धं करिष्यति एव। मिथ्यैष व्यवसायः स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्। भवान् स्वभावजेन स्वेन कर्मणा, ये स्वभावतः उत्पन्नाः सन्ति, भवता सह एव जाताः सन्ति, सः भावः, तेन कर्मणा भवान् बद्धः अस्ति। तद् भवान् कोऽपि तत् परिवर्तयितुं न शक्नोति। अतः कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशो, अवशः भवान् तदेव करिष्यसि। अतः ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि। स्वभावजेन कर्मणा यथा सर्वे बद्धाः सन्ति, तेन एव सर्वं जगत् एवं प्रवर्तते। अतः सर्वेषां भूतानां हृदये सः ईश्वरः, सः एव सर्वं चालयन् अस्ति, भ्रामयन् सर्वभूतानि यन्त्रारूढानि माया। तस्य माया, एषा माया याति सा माया। अतः यन्त्रारूढानि माया एवं एव एतत् सर्वं जगत् प्रवर्तमानम् अस्ति। अतः तम् ईश्वरं, यः सर्वत्र व्याप्तः अस्ति, सर्वेषां प्राणिनां हृदयेषु अस्ति, तम् ईश्वरं, तत् आत्मतत्त्वं, तत् परमात्मतत्त्वं
भवान् शरणं गच्छ, तमेव शरणं गच्छ। सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वत। तर्हि तस्य प्रसाद, तस्य ईश्वरस्य प्रसाद, यदि भवान् शरणं गच्छति तम् अवगच्छति, तद्रूपः भवान् भवति, तर्हि तस्य प्रसादेन भवान् शान्तिं प्राप्तुं शक्नोषि, प्रसन्नतां प्राप्तुं शक्नोषि, सुखं प्राप्तुं शक्नोषि, शाश्वतं पदं तदेव। एतदेव ज्ञानम्, एतदेव गुह्यं, गुह्यात् गुह्यतरं ज्ञानम् एतदेव। जनाः न अवगच्छन्ति, तेन गुह्यमिति मन्यन्ते। अतः एतद् गुह्यात् गुह्यतरं मया कथितमस्ति, भवान् चिन्तयतु। विमृशैदशेषेण यथेच्छसि तथा। यत् सर्वं मया वक्तव्यमासीत् तत् सर्वम् उक्तम्, अधुना भवान् यथा इच्छसि तथा करो। सर्वगुह्यतमं भूय। वस्तुतः अत्र समाप्तं, परन्तु भगवान् अर्जुने एवं प्रीणाति तत् पुनः सः कथयितुम् इच्छति। तदेव अत्यन्तं समासेन कथयति। सर्वगुह्यतमं भूय शृणु मे परमं वचः, इष्टोऽसि मे दृढमिति। भवति अहं प्रीणामि, भवान् मम इष्टः, अतः तव हितार्थम् अहं वदामि। मन्मना भव, मद्भक्तः भव, मद्याजी भव, मां नमस्कुरु, माम एव एष्यसि सत्यं ते प्रतियाने प्रियोऽसि। भवान् तम् ईश्वरं शरणं गच्छ इति वदति, मां शरणं गच्छ, मां नमस्कुरु इति वदति। अतः अहमेव सः ईश्वरः इति भगवतः कथनम्। अतः यदा सः माम् इति वदति तदा तदेव सः एव ईश्वरः, यः सर्वव्याप्तः अस्ति। तत् परमात्मतत्त्वं येन एतत् सर्वं जगत् निर्मितम् अस्ति, सः एव परमात्मा। तर्हि मन्मना भव, तस्य चिन्तनं करोतु, तस्य मननं करोतु, मद्भक्तः भवतु, मां नमस्कुरु, तेन भवान् मां प्राप्तुं शक्नोति, ईश्वरत्वं प्राप्तुं शक्नोति, ईश्वरः भवति। एतदहं प्रतिज्ञापूर्वकं कथयामि। ईश्वरः प्रतिज्ञां न करोति सामान्यतः, परन्तु अत्र सः करोति। सत्यं ते प्रतियाने, सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि। सर्वधर्मान् परित्यज्य, अन्यत् सर्वं त्यजतु, मामेकं शरणं। धर्मः एषः, धर्मः एषः, एतत् करोमि तत् करोमि, सर्वं चिन्तनं त्यजतु। ते मम गुरवः पितामहः, एषः तेषां सेवा इति मम धर्मः, एतद्वा अन्यद्वा सर्वं त्यजतु। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि। मम शृणु, मा शुचः, दुःखं। एवं सा सांत्वयति, तं बोधयति, अत्यन्तं प्रेम्णा बोधयति, विविध प्रकारेण बोधयति। अत्र भगवतः कथनं समाप्तम्। अतः अग्रे एतत् सर्वम् अत्यन्तं महत्वपूर्णं यत् कथनं, तत् भगवतः उपदेशः, सः विश्वे सर्वेषां कृते भवतु। अग्रे अपि तस्य प्रवर्तनं भवेत्, सर्वेषां कृते भवेत्। तदर्थम् अग्रे ग्रन्थ समाप्तेः केचन श्लोकाः सन्ति। अनन्तरम् अर्जुनस्य स्वगतं साक्षात्, यत् नष्टो मोहस्मृतिर्लब्धा तत्प्रसादात् मया अंगीकरोमि। शाधि मां त्वां प्रपन्नम् इति तेन आरम्भे उक्तम्, धर्म सम्मूढचेतः अहम् इति तेन उक्तम्। अत्र भगवान् कथयति, अत्र अर्जुनः कथयति, नष्टो मोह स्मृतिर्लब्धा तत्प्रसादात् मयाच्युत स्थितोऽस्मि गतसन्देहः, सन्देहः गतः। धर्म सम्मूढ आसम्, तत्सर्वं समाप्तं, करिष्ये वचनम्।
भवान् यथा वदति तथा करोमि, युद्धं करोमि इत्यहं संजयस्य एतादृशं वचनं। यद् भगवद्गीतायाः श्रवणेन संजयः कथं हर्षितः, हृष्यामि च पुनः पुनः, हृष्यामि च मुहुर्मुहुर् सः एवं तस्य आनन्दः साक्षात् भगवतः तद् रूपं तेन दृष्टं। तद् वयं अधुना भगवद्गीतां पठामः, तद्विषये शृण्मः, चिन्तयामः, अस्माकं मनसि अपि आनन्दः जायते। परन्तु तदा यदा सः सर्वं दृष्टवान्, तत् साक्षात् भगवान् अर्जुनं बोधयन् अस्ति, तस्य शरीरे रोमाञ्चः जातः। तादृशः भावः तस्य मनसि यः आगतः, तेन तस्य मुखात् सहजतया सत्यम् आयाति। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवामीतिर्मतिर्। एतद् विश्वासेन कथयति यत् योगेश्वरः कृष्णः यत्र वर्तते, धनुर्धरः पार्थः यत्र विद्यते, यत्र भगवदधिष्ठानमस्ति, प्रयत्नः अपि अस्ति, एवं द्वयमपि यत्र वर्तते तत्र जयः यशः तु निश्चितं। विजय तत्र श्रीः विजयः भूतिः वैभवम् एवं सर्वं भवति इति विश्वासेन संजयः कथयति। एवं एषः अन्तिमः श्लोकः तु सम्पूर्ण गीतायाः सारः यत्र दृश्यते तादृशः श्लोकः अस्ति। एवं एषः 18 अध्यायः। अस्मिन् अध्याये भगवतः यत् कथनं, यः उपदेशः सारांशरूपेण सर्वत्र आगतः अस्ति। वयम् अस्माकं गीताशिक्षणकेन्द्रे अस्य अध्यायस्य प्रत्येकं पदस्य विवरणं पश्यामः, तस्य व्याकरणं पश्यामः, अर्थं पश्यामः। तेन इतोपि एषः अध्यायः अस्माकं कृते स्पष्टः भवेत्। गीतायाः चिन्तनं तु पुनः पुनः करणीयमेव। पुनः पुनः एतत् अस्माभिः करणीयं। तादृशम् एतत् एषः उपदेशः अस्ति भगवतः अस्माकं सर्वेषां कृते। अर्जुनस्य निमित्तेन वयमपि एतादृशं सुधामृतम् उपदेशामृतं प्राप्तवन्तः। वयं सर्वे भाग्यवन्तः। अतः भगवद्गीता विषये एतत् चिन्तनं वयं पुनः पुनः कुर्मः। अनेन चिन्तनेन तादृशं तस्य उपदेशस्य आचरणं कर्तुं वयं प्रयतामहे। तेन अस्माकं जीवनस्य अपि साफल्यं भवेत्। भवतां सर्वेषां कारणेन एतस्य चिन्तनं कर्तुं मयापि अवसरः प्राप्तः। अतः भवतां सर्वेषां ऋणी अस्मि। नमस्कारः। धन्यवादः महोदय। शिरीष महोदयस्य अद्यतनीय निरूपणं, शिखर निरूपणं, कलश निरूपणं इति व्याख्यातुं शक्यते। कठिनतमस्य विषयस्य कथं सरलतमं प्रतिपादनं कर्तुं शक्यते, एषः प्रवचनः तस्य प्रमाणः अस्ति इति अहं मन्ये। 18 अध्यायस्य माध्यमेन एकाध्यायी गीता सह सुलभतया, सहजतया, सरलतया बोधितवान्। 18 मासेभ्यः पूर्वं गीता प्रवचनस्य यज्ञं, गीता प्रवचनस्य यज्ञस्य प्रारंभः जातः। गीता प्रवचन यज्ञ नाम ज्ञानयज्ञ। तर्हि ज्ञानयज्ञस्य प्रारंभं तु भवति, परन्तु तस्य
समापनं वा अन्तं तस्य अन्तः वा समापनः नास्ति इति वयं सर्वे जानीमः। एकस्य यज्ञस्य समारोपः अन्यस्य यज्ञस्य प्रारम्भः भवति। एकस्य यज्ञस्य एकस्य तस्य अन्यस्य यज्ञस्य प्रारम्भः भवति, तेन द्वितीययज्ञस्य बीजारोपणं भवति, अन्यस्य यज्ञस्य बीजारोपणं भवति। अतः गीता प्रश्नोत्तरी नाम्नः नूतनः यज्ञः प्रारम्भः तस्य यज्ञस्य प्रारम्भः भविष्यति। अग्रिम मासस्य प्रथमसप्ताहस्य शुक्रवासरतः गीता प्रश्नोत्तरी नाम्नः यज्ञस्य प्रारम्भः भविष्यति। गीता प्रश्नोत्तरी यज्ञस्य ऋत्विक अस्ति डॉक्टर रामचंद्र सिधये महोदय। डॉक्टर रामचंद्र सिधये महोदय सर्वान् सुपरिचितः अस्ति, सर्वे जानन्ति। सः लौकिकदृष्ट्या तस्य शिक्षणम् अचेतनशास्त्रज्ञ इति अस्ति। अचेतनशास्त्रज्ञ नाम भूलतज्ञः सः अस्ति। परन्तु 5-6 वर्षेभ्यः पूर्वं सः संस्कृतपठनं प्रारम्भं कृतवान्। 5-6 वर्षेषु सः गीता संस्कृतपण्डितः अभवत्। अस्माकं एकः गणः अस्ति, शङ्कासमाधान नाम गणः अस्ति, वाट्सप् गणः अस्ति। तत्र बहवः छात्राः तथा बहवः अनुवर्तनवर्गशिक्षकाः विविधाः शङ्काः पृच्छन्ति। तस्य समाधानं सः सम्यक् रीत्या करोति। अनन्तरं तस्य गीताभ्यासः अपि सम्यक् अस्ति। अस्मासु बहवः ये छात्राः ये गीता पाठ्यक्रमः पठन्तः सन्ति, ते प्रायः सर्वे तस्य छात्राः सन्ति। 2-3 वर्षेभ्यः पूर्वं सः गीता पठनस्य प्रारम्भं कृतवान्। सः 2-3 वर्षेभ्यः गीता पाठयन् अस्ति। तस्य गीताभ्यासः सर्वांगेण सः गीताभ्यासः करोति। तस्य गीतायाः व्याकरणं भवतु, गीतासु ये श्लोकाः सन्ति तेषां मीमांसा भवतु, अथवा गीतायाः तत्त्वज्ञानं भवतु, अथवा गीतायाः कलाकृतिदृष्ट्या तस्याः मूल्यमापनं भवतु, किमपि भवतु, सः सर्वं जानाति। तस्य गीताभ्यासः सर्वस्पर्शी सर्वगामी अस्ति। अतः सः अग्रिममासस्य शुक्रवासरतः गीता प्रश्नोत्तरी नाम्नः यज्ञस्य ऋत्विकः अस्ति, यज्ञस्य प्रारम्भं करोति। तर्हि तस्य गीता प्रश्नोत्तरी यज्ञस्य अथवा सत्रस्य वयं वदामः स्वरूपं कथमस्ति, कथं प्रचलिष्यति सत्रम् इत्यस्य विषये रामचंद्र महोदय स्वयं वदेत् इति अहं प्रार्थये। सर्वेभ्यो नमो नमः। आदौ एव एकं स्पष्टीकरोमि। तत्र किमस्ति,
अत्र प्रथममेव एतद् वक्तव्यमस्ति, अहं न यथा प्रमोद महोदयेन उक्तमस्ति तादृशं तत्तु प्रमोद पाठक महोदयस्य प्रेम अस्ति केवलं मम विषये, अतः एतत् सर्वं तेन उक्तमस्ति। अहं तु न विद्वान्, अहं न ज्ञानी, अहं तु न पण्डितः अपि, केवलं अहमेकः अभ्यासकः, अभ्यासं करोमि नित्यं, तस्य एतद् वक्तुं शक्यते। तर्हि अतः अत्र प्रश्नः उदेति, एषः रामचन्द्रः कः, सः किं वदेत् अस्माकम् इति तु शक्यमस्ति, सर्वं शक्यमस्ति। तर्हि किन्तु किम् अस्ति, यद्यपि अहं न पण्डितः, तर्हि अहम् अन्वेषकः, उत्तमः अन्वेषकः, कुत्र कुत्र किं किं लभ्यते इति अहं सम्यक् रीत्या ज्ञातुं शक्नोमि, तत्र तस्य उपयोगं कृत्वा एतत् सर्वं स्थापयितुं शक्नोमि। तदर्थं तर्हि यथा गीतारस्य मध्ये लोकमान्य टिळक महोदयेन साक्षात् उक्तमस्ति प्रारंभे एव, संतांची उच्चिष्टे बोलतो उत्तरे कायम्या पामरे जाणावे हे। तर्हि स तुकाराम महाराजेन उक्तमस्ति, तत् टिळक महोदयः वदति, तथा ज्ञानेश्वर महोदय अपि ज्ञानेश्वरी यदा प्रारम्भं करोति तदा ते ज्येष्ठाः, ते अमृततुल्यः वा पण्डिताः ईदृशं वदन्ति, तर्हि अहं तु कोऽपि नास्मि इति तु ज्ञातव्यमेव। किन्तु किमस्ति, अस्मासु तु बहवः विद्वांसः तु सन्ति एव, ते किन्तु किम् अभवत्, मम अनुभवं वदामि, यदा मम अभ्यासस्य प्रारम्भः जातः तदा अस्माकं बहवः शङ्काः आसन्। तदा शिरीष महोदयमपि उक्तवान्, सः अपि जानाति इदानीम्, अहं बहुवारं महोदयम् उक्तवान्, अरे अहं तु प्रशिक्षितः संस्कृतभारत्याः शिक्षकः, तर्हि तत् मम शङ्कानिवारणं तु प्रथमं भवेदेव, मम अधिकारः, तर्हि तदर्थं किमपि तु करणीयमेव। तर्हि शिरीष महोदयेन अपि प्रयत्नः कृतः, तत्र प्रसाद जोशी महोदयस्य योजना कृता, अन्ये अपि आसन्, किन्तु किं भवति स्म, अस्माकं शङ्का तु बहु लघु आसन्, लघु इत्युक्ते बेसिक्, ते तु बहु विद्वांसः जनाः, तेषाम् अपेक्षया एते प्रश्नाः तेषां कृते तु बहु बेसिक् आसन्, अतः ते जामिताः भवन्ति स्म। आदौ प्रारम्भे तु वदन्ति स्म, अनन्तरं बहु क्षुल्लक प्रश्नाः सन्ति इति मत्वा अनन्तरं किञ्चित् जामिताः भवन्ति स्म। तदा मया किं चिन्तितं, एतत्तु सर्वेषां कृते एतद् आवश्यकमेव अस्ति, कि तत्र कोऽपि वदेत्, शङ्कानिवारणार्थं कोऽपि भवेत्, तर्हि मम स्तरे या शङ्कानिवारणं या शङ्काः निवारणं कर्तुं शक्नोमि, तर्हि तद् मया करणीयम्। अन्यथा अन्वेषणं कृत्वा वक्तव्यं, तेन किं भवति, मम स्वार्थः अपि अस्ति। स्वार्थः इत्युक्ते सार्थे स्वमं करोमि। अहं पाठनस्य प्रारम्भः अपि मम जाता, यदा पाठनस्य प्रारम्भः तदापि मम पूर्णं ज्ञानं तु नासीत् एव, किन्तु पठनेन पाठनम् इति बहु महत्त्वपूर्णमस्ति। अतः पाठनस्य प्रारम्भः तत्र केचन बलिपशवः आसन् मम कृते, तर्हि ते मां सोढुं शक्तवन्तः, तर्हि तेन मम लाभः अभवत्। अतः एतत् सर्वं यदि अहं वदामि, तर्हि शङ्कानिवारणार्थं यदि अहं प्रयत्नं करिष्यामि, तत्र अहम् अन्वेषकः, अहम् उक्तवान्। इदानीं किम् अस्ति, अहं यद्यत् न जानामि, तर्हि ये ज्येष्ठाः सन्ति तैः सह इदानीं मम उत्तमः सम्पर्कः अस्ति। उदाहरणार्थं नीरेश बोडस महोदयः अस्ति, प्रसाद जोशी महोदयः अस्ति, संभाजी पाटिल महोदयः अस्ति, अभिजित तोडकर महोदयः अस्ति, शिवराम कुलकर्णी महोदयः अस्ति, तथा शिरीष राव तु अस्ति एव, अस्माकमेव, परांजपे महोदयः अस्ति। तादृशाः बहवः जनाः इदानीं मम कृते उपलब्धाः सन्ति, अतः अहं तान् सर्वान् पीडयिष्यामि। तर्हि अहं केवलम् अत्र पोस्ट्मन् इति कार्यं करिष्यामि। तर्हि प्रश्नान् स्वीकृत्य उत्तराणाम् अन्वेषणं कृत्वा यत्र मम स्तरे यत् शक्यमस्ति तत्, अन्यथा ज्येष्ठैः मार्गदर्शनं स्वीकृत्य अहं वदिष्यामि। तदर्थं किम् आवश्यकमस्ति, तर्हि
प्रथम मासस्य प्रथमेषु 15 दिनेषु प्रश्नानां किं सङ्कलनं भवेत्। अतः सर्वे प्रथमं 15 दिनाङ्कपर्यन्तं स्वस्य स्वस्य शङ्काः कीदृशाः शङ्काः भवेयुः, तत्र व्याकरणस्य विषये भवेयुः वा किमपि भवेयुः, तेन मम कृते समयः प्राप्यते। अतः अनन्तरं यथा प्रथमे शुक्रवासरे अहं प्रयत्नं करिष्यामि उत्तरान् दातुं। तर्हि एतत् अस्ति। तर्हि प्रथमं तत्र एकः गूगल् फार्म् निर्मितः अस्ति। तत्र स्वस्य नाम किमपि सर्वं तत्र आवश्यकमस्ति, तत् पूरयित्वा स्वस्य प्रश्नं तत्र स्वस्य प्रश्नः तत्र स्थापनीयः। तेन अहं ज्ञातुं शक्ष्यामि के प्रश्नाः सन्ति इति, तस्य प्रयत्नं करिष्यामि। अतः अन्ते एकमेव एतत्तु वदिष्यामि, एकं वक्तुम् इच्छामि, वक्तुकामः अस्मि। यत्र चेष्टाः तु बहवः सन्ति। यत्र यदा वयं पश्यामः आपणे तु BMW अस्ति, किन्तु यथा मराठीमध्ये वदन्ति लंकेत सोन्याच्या विटा, माझ्यासाठी त्याचा काय उपयोग। मम कृते रामचंद्र तत्र भवेत् BMW, किन्तु मम कृते उपलब्धः कः रामचन्द्रः। सः तस्य द्विचक्रिका अस्ति, BMW भवेत् आपणे, किन्तु मम कृते एषा द्विचक्रिका अस्ति रामचन्द्रमहोदयस्य रूपेण। तस्य लाभम् अहं स्वीकरिष्यामि इति उक्त्वा स्थगयामि। अग्रिमे मासस्य प्रथमे शुक्रवासरे पुनर्मिलामः। तदा शङ्कानिवारणार्थं प्रयत्नं कुर्मः। धन्यवादः। धन्यवादः महोदय। सर्वेषां कृते एकं निवेदनं कर्तुम् इच्छामि। गीता प्रश्नोत्तरी सत्रमस्ति, तर्हि अधिकया संख्यया अथवा अधिकान्तां पृच्छन्तु। रामचन्द्र महोदयं पीडयन्तु। तर्हि श्रीश महोदयम् अहं धन्यवादं ददामि। 18 मासतः एषः उपक्रमः महोदयेन बहु उत्तमरीत्या एषः चालितः। भगवद्गीतायाः अध्ययनं, पठनं, कण्ठस्थीकरणं, चिन्तनं, मननं बहु महत्त्वपूर्णम् अस्ति। तेषु तत्र क्रमेण उपसंहारः उपक्रमः प्रथमाध्यायेन तत्र उपक्रमः जातः। 18 अध्यायेन तत्र महोदयेन उपसंहारः अपि कृतः। तत्र क्रमेण श्रवणं, क्रमेण पठनम् एषः एकः महत्त्वपूर्णभागः। तर्हि अस्माकं कृते बहु लाभः जातः। एकवारम् अहं महोदयं धन्यवादम् अहं ददामि। तथा नूतन प्रकल्पस्य कृते अपि मम शुभाशयः। अस्तु, शिवराम महोदय, भवतः साहाय्यमपि आवश्यकम्। आमामां तत् कुर्मः। अधुना अस्माकं पश्चिम महाराष्ट्र प्रान्ते बहवः नाम गीतातज्ञाः तत्र सन्ति। सर्वेषाम् उपयोगं स्वीकुर्मः। शान्तिमन्त्रेण समापनं कुर्मः। कोऽपि वक्तुम् इच्छति वा? समापनं कुर्मः वा कोऽपि वक्तुम् इच्छति? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।